सर्वेभ्यः नमो नमः। सुप्रभातं च। भरतमुनेः नाट्यशास्त्रस्य द्वितीयो अध्यायः। भरतस्य वचः श्रुत्वा पप्रच्छुर्मुनयस्ततः भगवन् श्रोतुमिच्छामो यजनं रङ्गसंश्रयम् अथवा याः क्रियास्तत्र लक्षणं यच्च पूजनं भविष्यद्भिर्नरेः कार्यं कथं तन्नाट्यवेश्मनि इहादिर्नाट्ययोगस्य नाट्यमण्डप एव हि तस्मात् तस्यैव तावत् त्वं लक्षणं वक्तुमर्हसि। तेषां तु वचनं श्रुत्वा मुनीनां भरतो ब्रवीत् लक्षणं पूजनं चैव श्रूयतां नाट्यवेश्मनः दिव्यानां मानसी सृष्टिर्गृहेषु भवनेषु च नराणां यत्नतः कार्या लक्षणाभिहिताः क्रियाः श्रूयतां तद्यथा यत्र कर्तव्यो नाट्यमण्डपः तस्य वास्तु च पूजा च यथा योज्या प्रयत्नतः इह प्रेक्षागृहं दृष्टा धीमता विश्वकर्मणा त्रिविधः सन्निवेशश्च शास्त्रतः परिकल्पितः विकृष्टश्चतुरस्रश्च त्रिस्रश्चैव तु मण्डपः तेषां त्रीणि प्रमाणानि ज्येष्ठं मध्यं तथा वरं प्रमाणमीशां निर्दिष्टं हस्तदण्डसमाश्रयम् शतं चाष्टौ चतुष्षष्टिर्हस्ताद्वात्रिंशदेव च अष्टाधिकं शतं ज्येष्ठं चतुष्षष्टिस्तु मध्यमं कनीयस्तु तथा भीष्म हस्ताद्वात्रिंशदिष्यते देवानां तु भवेत् ज्येष्ठं नृपाणां मध्यमं भवेत् शेषाणां प्रकृतीनां तु कनीयः संविधीयते प्रमाणं यच्च निर्दिष्टं लक्षणं विश्वकर्मणा प्रेक्षागृहाणां सर्वेषां तच्चैव हि निबोधत अनुरजश्च बालश्च लिक्षायूकायवस्तथा अङ्गुलं च तथा हस्तो दण्डश्चैव प्रकीर्तितः अनुगोष्ठौ रजः प्रोक्तं तान्यष्टौ बालमुच्यते बालास्त्वष्टौ भवेत् लिक्षा यूकालिक्षाष्टकं भवेत् यूकास्त्वष्टौ यवोज्ञेयो यवास्त्वष्टौ तथाङ्गुलम् अङ्गुलानि तथा हस्तश्चतुर्विंशतिरुच्यते चतुर्हस्तो भवेत् दण्डो निर्दिष्टस्तु प्रमाणतः अनेनैव प्रमाणेन वक्ष्यामि येषां विनिर्णयं चतुष्षष्टिकरान् कुर्यात् दीर्घत्वेन तु मण्डपं द्वात्रिंशतं च विस्तारान् मर्त्यानां यो भवेदिह अत ऊर्ध्वं न कर्तव्यः कर्तृभिर्नाट्यमण्डपः यस्मादव्यक्तभावं हि तत्र नाट्यं व्रजेदिति मण्डपे विप्रकृष्टे तु पाठ्यमुच्चारितस्वरम् अनिस्सरणधर्मत्वात् विस्वरत्वं भृशं व्रजेत् यच्चाप्यास्य गतो भावो नानादृष्टिसमन्वितः सवेश्मनः प्रकृष्टत्वात् व्रजेदव्यक्ततां परां प्रेक्षागृहाणां सर्वेषां तस्मान्मध्यममिष्यते यावत् पाठ्यं च गेयं च तत्र श्रव्यतरं भवेत् देवानां मानसी सृष्टिर्गृहेषु भवनेषु च यज्ञभावाभिनिष्पन्नाः सर्वे भावा हि मानुषाः तस्माद्देवकृतेर्भावैर्न विस्पर्धेत मानुषः मानुषस्य तु गेहस्य सम्प्रवक्ष्यामि लक्षणं भूमेर्विभागं पूर्वं तु परीक्षेद प्रयोजकः
ततो वास्तु प्रमाणेन प्रारभेद शुभेच्छया समास्थिरा तु कठिना कृष्णा गौरी च या भवेत् भूमिस्तत्रैव कर्तव्यः कर्तृभिर्नाट्यमण्डपः प्रथमं शोधनं कृत्वा लाङ्गलेन समुत्कृषेत् अस्थिकीलकपालानि तृणगुल्मांश्च शोधयेत् शोधयित्वा वसुमतीं प्रमाणं निर्दिशेत् ततः पुष्यनक्षत्रयोगेन शुक्लं सूत्रं प्रसारयेत् कार्पासं बाल्बजं वापि मौञ्जं वाल्कलमेव च सूत्रं बुधैस्तु कर्तव्यं यस्य छेदो न विद्यते अर्थचिह्ने भवेत् सूत्रे स्वामिनो मरणं ध्रुवम् त्रिभागच्छिन्नया रज्ज्वा राष्ट्रकोपो विधीयते छिन्नायां तु चतुर्भागे प्रयोक्तुर्नाश उच्यते हस्तात् प्रभ्रष्टया वापि कश्चित् स्वपचयो भवेत् तस्मात् नित्यं प्रयत्नेन रज्जुग्रहणमिष्यते कार्यं चैव प्रयत्नेन मानं नाट्यगृहस्य तु मुहूर्तेनानुकूलेन तिथ्यासुकरणेन च ब्राह्मणां तर्पयित्वा तु पुण्याहं वाजयेत् ततः शान्तितोऽयं ततो दत्त्वा ततः सूत्रं प्रसारयेत् चतुष्षष्टिकरान् कृत्वा द्विधा कुर्यात् पुनश्च तान् पृष्ठतो यो भवेद्भागो द्विधा भूतस्य तस्य तु सममर्थविभागेन रङ्गशीर्षं प्रकल्पयेत् पश्चिमे च विभागेऽथ नेपथ्यगृहमादिशेत् विभज्य भागान् विधिवत् यथावदनुपूर्वशः शुभे नक्षत्रयोगे च मण्डपस्य निवेशनं शङ्खदुन्दुभिर्घोषं मृदङ्गप्पणवादिभिः सर्वातौद्यैः प्रणुदितैः स्थापनं कार्यमेव तु उत्सार्याणि त्वनिष्टानि पाषण्ड्याश्रमिणस्तथा काषायवसनाश्चैव विकलाश्चैव ये नराः निशायां च बलिः कार्यो नानाभोजनसंयुतः गन्धपुष्पफलोपेतो दिशो दश समाश्रितः पूर्वेण शुक्लान्नयुतो नीलान्यो दक्षिणेन च पश्चिमेन बलिः पीतो रक्तश्चैवोत्तरेण तु यादृशं दिशि यस्यां तु दैवतं परिकल्पितं तादृशस्तत्र दातव्यो बलिर्मन्त्रपुरस्कृतः स्थापने ब्राह्मणेभ्यश्च दातव्यं घृतपायसं मधुपर्कस्तथा राज्ञै कर्तृभ्यश्च गुडौदनं नक्षत्रेण तु कर्तव्यं मूलेन स्थापनं बुधैः मुहूर्तेनानुकूलेन तिथ्यासुकरणेन च एवं तु स्थापनं कृत्वा भित्तिकर्म प्रयोजयेत् भित्तिकर्मणि निर्वृत्ते स्तम्भानां स्थापनं ततः तिथिनक्षत्रयोगेन शुभेन करणेन च स्तम्भानां स्थापनं कार्यं रोहिण्याश्रवणेन वा आचार्येण सुयुक्तेन त्रिरात्रोपोषितेन च स्तम्भानां स्थापनं कार्यं प्राप्ते सूर्योदये शुभे प्रथमे ब्राह्मणस्तम्भे सर्पिः सर्षपसंस्कृतः सर्वशुक्लो विधिः कार्यो दद्यात् पायसमेव च ततश्च क्षत्रियस्तम्भे वस्त्रमाल्यानुलेपनं सर्वं रक्तं प्रदातव्यं द्विजेभ्यश्च गुडौदनं वैश्यस्तम्भे विधिः कार्यो दिग्भागे पश्चिमोत्तरे सर्वं पीतं प्रदातव्यं
द्विजेभ्यश्च कृतौतनम् शूद्रस्तम्भे विधिः कार्यः सम्यक् पूर्वोत्तराश्रये नीलप्रायं प्रयत्नेन कृसरं च द्विजाशनम् पूर्वोक्तब्राह्मणस्तम्भे शुक्लमाल्यानुलेपने निक्षिपेत् कनकं मूले कर्णाभरणसंश्रयम् ताम्रं चाधः प्रदातव्यं स्तम्भे क्षत्रियसज्ञके वैश्यस्तम्भस्य मूले तु रजतं सम्प्रदापयेत् शूद्रस्तम्भस्य मूले तु दद्यादायसमेव च सर्वेष्वेव तु निक्षेप्यं स्तम्भमूलेषु काञ्चनं स्वस्ति पुण्याः घोषेण जयशब्देन चैव हि स्तम्भानां स्थापनं कार्यं पुष्पमाला पुरस्कृतं रत्नदानैः स गोदानैर्वस्त्रदानैरनल्पकैः ब्राह्मणां तर्पयित्वा तु स्तम्भानुत्थापयेत्ततः अचलं चाप्यकम्प्यं च तथैवावलितं पुनः स्तम्भस्योद्धापने सम्यक् दोषा ह्येते प्रकीर्तिताः अवृष्टिरुक्ताचलने बलने मृत्युतो भयं कम्बने परचक्रात्तु भयं भवति दारुणं दोषैरेतेर्विहीनं तु स्तम्भमुद्धापयेत् शिवं पवित्रे ब्राह्मणस्तम्भे दातव्या दक्षिणा च गौः शेषाणां भोजनं कार्यं स्थापने कर्तृसंश्रयं मन्त्रपूतं च तद्देयं नाट्याचार्येण धीमता पुरोहितं नृपं चैव भोजयेन्मधुपायसैः कर्तॄनपि तथा शर्वान् कृसरां लवणोत्तरां सर्वमेवं विधिं कृत्वा सर्वातोद्यैः प्रवादितैः अभिमन्त्र्य यथा न्यायं स्तम्भानुत्थापयेच्छुषिः यथा चलो गिरिर्मेरु हिमवांश्च महाबलः जयावहो नरेन्द्रस्य तथा त्वमचलो भव स्तम्भद्वारं च भित्तिं च नेपथ्यगृहमेव च एवम् उद्धापयेत्तज्ञो विधिदृष्टेन कर्मणा रङ्गपीठस्य पार्श्वे तु कर्तव्यामत्तवारणी चतुस्तम्भसमायुक्ता रङ्गपीठप्रमाणतः अत्यर्थः स्तोत्सेधेन कर्तव्यामत्तवारणी उत्सेधेन तयोस्तुल्यं कर्तव्यं रङ्गमण्डपं तस्यां माल्यं च धूपं च गन्धं वस्त्रं तथैव च नानावर्णानि देयानि तथा भूतप्रियो बलिः आयसं तत्र दातव्यं स्तम्भानां कुशलैरथः भोजने कृसराश्चैव दातव्यं ब्राह्मणाशनम् एवं विधिपुरस्कारैः कर्तव्यामत्तवारणी रङ्गपीठं ततः कार्यं विधिदृष्टेन कर्मणा रङ्गशीर्षं तु कर्तव्यं षड्दारुकसमन्वितं कार्यं द्वारद्वयं चात्र नेपथ्यगृहकस्य तु पूरणे मृत्तिका चात्र कृष्णादेया प्रयत्नतः लाङ्गलेन समुत्कृष्य निर्लोष्टतृणशर्करं लाङ्गले शुद्धवर्णौ तु धुर्यौ योज्यौ प्रयत्नतः कर्तारः पुरुषाश्चात्र येङ्गदोषविवर्जिताः अहिनाङ्गैश्च वोढव्या
मृत्तिकापिटकैर्नवैः एवं विधैः प्रकर्तव्यं रङ्गशीर्षं प्रयत्नतः कूर्मपृष्ठं न कर्तव्यं मत्स्यपृष्ठं तथैव च शुद्धादर्शतलाकारं रङ्गशीर्षं प्रशस्यते रत्नानि चात्र देयानि पूर्वे वज्रं विचक्षणैः वैडूर्यं दक्षिणे पार्श्वे स्फटिकं पश्चिमे तथा प्रवाणमुत्तरे चैव मध्ये तु कनकं भवेत् एवं रङ्गशिरः कृत्वा दारुकर्म प्रयोजयेत् ऊहप्रत्यूहसंयुक्तं नानाशिल्पप्रयोजितं नानासञ्जवनोपेतं बहुव्यालोपशोभितं ससालभञ्जिकाभिश्च समन्तात् समलङ्कृतं निर्व्यूहकुहरोपेतं नानाग्रथितवेदिकं नानाविन्याससंयुक्तं चित्रजालगवाक्षकं सुपीडधारिणीयुक्तं कपोतालीसमाकुलं नानाकुट्टिमविन्यस्तैः स्तम्भैश्चाप्युपशोभितम् एवं काष्ठविधिं कृत्वा भित्तिकर्म प्रयोजयेत् स्तम्भं वा नागदन्तं वा वातायनमथापि वा कोणं वा सप्रतिद्वारं द्वारविद्धं न कारयेत् कार्यशैलगुहाकारो द्विभूमिर्नाट्यमण्डपः मन्दवातायनोपेतो निर्वातो धीरशब्दवान् तस्मान्निवातः कर्तव्यः कर्तृभिर्नाट्यमण्डपः गम्भीरस्वरतायेन कुतपस्य भविष्यति भित्तिकर्मविधिं कृत्वा भित्तिलेपं प्रदापयेत् सुधाकर्म बहिस्तस्य विधातव्यं प्रयत्नतः भित्तिष्वथ विलिप्तासु परिमृष्टासु सर्वतः समासु जातशोभासु चित्रकर्म प्रयोजयेत् चित्रकर्मणि चालेख्याः पुरुषास्त्रीजनास्तथाः लताबन्धाश्च कर्तव्याश्चरितं चात्मभोगजम् एवं विकृष्टं कर्तव्यं नाट्यवेश्मप्रयोक्तृभिः पुनरेव हि वक्ष्यामि चतुरस्रस्य लक्षणं समन्ततश्च कर्तव्या हस्ताद्वात्रिंशदेव तु शुभभूमिविभागस्थो नाट्यज्ञैर्नाट्यमण्डपः यो विधिः पूर्वमुक्तस्तु लक्षणं मङ्गलानि च विकृष्टे तान्यशेषाणि चतुरस्रेऽभिकारयेत् चतुरस्रं समं कृत्वा सूत्रेण प्रविभज्य च बाह्यतः सर्वतः कार्या भित्तिश्लिष्टेष्टका दृढा तत्राभ्यन्तरतः कार्या रङ्गपीठोपरि स्थिताः दश प्रयोक्तृभिस्तम्भाः शक्ता मण्डपधारणे स्तम्भानां बाह्यतश्चापि सोपानाकृतिपीठकम् इष्टकादारुभिः कार्यं प्रेक्षकाणां निवेशनं हस्तप्रमाणैरुत्सेथैर्भूमिभागः समुद्धितैः रङ्गपीठावलोक्यं तु कुर्यादासनजं विधिं षडन्यानन्तरे चैव पुनः स्तम्भान्यथा दिशम् विधिना स्थापयेत्तज्ञो दृढान् मण्डपधारणे अष्टौ स्तम्भान् पुनश्चैव तेषामुपरि कल्पयेत् स्थाप्यं चैव ततः पीठम् अष्टहस्तप्रमाणतः विद्धास्यम् अष्टहस्तं च
पीठं तेषु ततो न्यसेत् तत्र स्तम्भाः प्रदातव्यास्तज्ञैर्मण्डपधारणे धारणास्ते च शालस्त्रीभिरलङ्कृताः नेपथ्यगृहकं चैव ततः कार्यं प्रयत्नतः द्वारं चैकं भवेत् तत्र रङ्गपीठप्रवेशनं जनप्रवेशनं चान्यत् आभिमुख्येन कारयेत् रङ्गस्याभिमुखं कार्यं द्वितीयं द्वारमेव तु अष्टहस्तं तु कर्तव्यं रङ्गपीठप्रमाणतः चतुरस्रं समतलं वेदिकासमलङ्कृतं पूर्वप्रमाणनिर्दिष्टा कर्तव्यामत्तवारिणी चतुस्तम्भसमायुक्ता वेदिकायास्तु पार्श्वतः समुन्नतं समं चैव रङ्गशीर्षं तु कारयेत् विकृष्टे तून्नतं कार्यं चतुरस्रे समं तथा एवमेतेन विधिना चतुरस्रं गृहं भवेत् अतः परं प्रवक्ष्यामि त्र्यस्रगेहस्य लक्षणम् त्र्यस्रं त्रिकोणं कर्तव्यं नाट्यवेश्मप्रयोक्तृभिः मध्ये त्रिकोणमेवास्य रङ्गपीठं तु कारयेत् द्वारं तेनैव कोणेन कर्तव्यं तस्य वेश्मनः द्वितीयं चैव कर्तव्यं रङ्गपीठस्य पृष्ठतः विधिर्यच्चतुरस्रस्य भित्तिस्तम्भसमाश्रयः स तु सर्वः प्रयोक्तव्यस्त्र्यस्रस्यापि प्रयोक्तृभिः एवमेतेन विधिना कार्यानाट्यगृहाबुधैः पुनरेषां प्रवक्ष्यामि पूजामेवं यथाविधि। इति भारतीये नाट्यशास्त्रे प्रेक्षागृहलक्षणं नाम द्वितीयो अध्यायः समाप्तः। धन्यवादः।